अथ त्रिसप्ततितमः सर्गः। श्रुत्वा तु पितरं रुष्टं भ्रातरौ च विभासितौ भरतो दुःखसन्तप्त इदं वचनमब्रवीत्। किं नु कार्यं गतस्येह मम राज्येन शोचतः विहीनस्याथ पित्रा च भ्रात्रा पितृसमेन च। दुःखे मे दुःखमकरोत् प्रणीचारमिवाधता राजानं प्रीतभावस्तं कृत्वा रामं च तापसम्। कुलस्य त्वमभावाय कालरात्रिरिवागता अङ्गारमुपगुह्य स्म पिता मीनावभूतवान्। मृत्युमापादितो राजा त्वया मे पापदर्शिनी सुखं परिहृतं मोहात् कुलेऽस्मिन् कुलपांसनी। त्वां प्राप्य हि पिता मेत्य सत्यसन्धो मकाय साः तीव्रदुःखापि सन्तप्तो वृत्तो दशरथो नृपः। विनाशितो महाराजक् पिता मे धर्मवश्चलः कस्मत् प्रव्राजितो रामः कस्मादेव वनं गतः। कौसल्या च सुमित्रा च पुत्रशोकाभिपीडिते दुष्करं यदि जीवेतां प्राप्य त्वां जननीं मम। ननु त्वार्योऽपि धर्मात्मा त्वयि वृत्तिमनुत्तमां वर्तते गुरुवृत्तिघ्नो यथा मातरि वर्तते तथा ज्येष्ठा हि मे माता कौसल्या दीर्घदर्शिनी त्वयि धर्मं समास्ताय भगिन्यामिव वर्तते। तस्याः पुत्रं कृतात्मानं चीलवल्कलवाससं प्रस्ताप्य वनवासाय कथं पापी न शोचसि। अपापदर्शनं सूरं कृतात्मानं यशस्विनं प्रव्राज्य चीरवसनं किं नु पश्यसि कारणं। लुप्ताया विदितो मन्येन तेहं राघवं प्रति तदाख्यनर्थो राज्यार्थं त्वया नीतो महानयम्। अहं कि पुरुषव्याघ्रावपश्यन् रामलक्ष्मणौ केन शक्तिप्रभावेण राज्यं रक्षितुमुत्सहे। तं कि नित्यं महाराजो बलवन्तं महाबलः उपाश्रितो भूद्धर्मात्मा मेरुर्मेरुवनं यथा। सोऽहं कथमिमं भारं महाधुर्यसमुद्धृतं दम्योधुरमिवासाद्य वहेयं केन चौजसा। अथवा मे भवेश्चक्तिर्योगैर्बुद्धिबलेन वा सकामं न करिष्यामि त्वामहं पुत्रगर्दिनी। न मे विकाङ्क्षा जायेत त्यक्तुं त्वां पापनिश्चयाम्। यदि रामस्य नावेक्षा त्वयि स्यान्मातृवत् सदा। उत्पन्ना तु कथं बुद्धिस्तवेयं पापदर्शिनी साधुचारित्रविभ्रष्टे पूर्वेषां नो विगर्हिता। अस्मिन् कुले हि सर्वेषां चेष्टो राज्येऽभिषिच्यते अपरे भ्रातरस्तस्मिन् प्रवर्तन्ते समाहिताः। न हि मन्ये नृशंसि त्वं राजधर्ममवीक्षसि गतिं वा न विजानासि राजवृत्तस्य शाश्वतीं। सततं राजवृत्तिः ज्येष्ठो राज्येऽभिषिच्यते राज्ञा मे तत्समं तक्ष्यादिक्ष्वाकूणां विशेषतः। तेषां धर्मैकरक्षाणां कुलचारित्रयोगिनाम् अत्र चारित्रसौन्दर्यं त्वां प्राप्य विनिवर्तितं। तवापि सुमहाभागा जनेन्द्राः कुलपूर्वगाः बुद्धिर्मोहकदमयं सम्भूतस्त्वयि गर्हितः। न तु कामं करिष्यामि तवाकं पापनिश्चये त्वया व्यसनमारब्धं जीवितान्तकरं मम। एष त्विदानीमेवाहमप्रियार्थं तवानखं निवर्तयिष्यामि वनात् भ्रातरं स्वजनप्रियं। निवर्तयित्वा रामं च तस्याहं दीप्ततेजसः
सभूतो भविष्यामि सुस्थिरेणान्तरात्मना इत्येव मुक्त्वा भरतो महात्मा प्रियेतरैर्वाक्यगणैः संस्तान् शोकातुरश्चापि ननादभूयकाम् सिंको यदा पर्वतगह्वरस्तकाम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये अयोध्याकाण्डे 73वः सर्गः।